श्री स्वामी समर्ता, स्वामी समर्थ समर्थ अमृत संदेश अमृतसन्देश मंत्र य वैति वैदिकामन्त्रदृशापुराणा इन्द्रं यं यमं मातरिश्वान् आहु वेदान्ति नो निर्वचनीयकं य ब्रह्मशब्देन विनिदर्शनन्ति शैवा वयमिशं शिव यत्यवोचन् य वैष्णवा विष्णुरीति स्तुवन्ति बुद्धस्तितानिति जयना सते श्रीकालेति च सेकस् स्थ शास्तेति केचित् कितिचित् कुमार स्वामीति मातेति पितेति भक्त्या य प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयं स एक एव प्रभुरद्वितीयं श्रीगुरुदत्ताञ्च कृपेने हे नववर्ष सर्वांना आरोग्य शांती व समृद्धी चिंतन श्री गुरुदेव दत्त वा चिंतन श्री गुरुदेव दत्त श्री स्वामी समर्थ